नमस्कार मित्राणि शुभसन्ध्या। संस्कृतशिक्षणस्य विधीनां विषये वयं यदा चर्चां प्रारम्भं कृतवन्तः तस्मिन् समये बहूनां तत्र एकं निवेदनमासीत् यद् अनुवादशिक्षणसम्पर्के स्वतन्त्रं वीडियों भवतु इति। तत्र व्याकरणसम्पर्कीय अभवत् पुनश्च भिन्नभिन्नसम्पर्के प्रत्यक्षविधिः पद्धतिः व्याकरण अनुवादपद्धतिः एतेषां विषये अभवत् एव। व्याकरणशिक्षणाय किं करणीयं तस्मिन् विषये अपि चर्चा सञ्जाता। अनन्तरं तत्र निवेदनमासीत् अनुवादशिक्षणसम्पर्के स्वतन्त्रम् एकं वीडियो भवतु इति। अतः अद्य वयम् अनुवादशिक्षणं छात्राणां कृते वयं कथम् अनुवादं पाठयामः येन छात्राणां सम्यक्तया ज्ञानं भवितुम् अर्हति तदर्थं बहूनां तत्र निवेदनमासीत् अनुवादशिक्षणसम्पर्के। अतः वयम् अद्य चर्चां कुर्मः अनुवादशिक्षणसम्पर्के। अनुवादशिक्षणस्य उद्देश्यं किम् अस्ति, तस्य कर्तव्यं किं भवति, अनुवादशिक्षणस्य किं किं करणीयं, तत्र अनुवादशिक्षणार्थं कति पद्धतयः सन्ति, अनुवादः कतिषु भागेषु विभक्तः, एतेषु सर्वेषु विषयेषु साम्प्रतिकसमये वयं चर्चां कुर्मः एव। यदि भवन्तः CHT निमित्तं सिद्धतां कुर्वन्ति अथवा CTET निमित्तं तर्हि निश्चयेन एतत् सर्वं कुर्वन्तु। मुख्यरूपेण टेलिग्राम् मध्ये प्रविशन्तु, ततः भवन्तः PDF आदिकं तु निश्चयेन प्राप्स्यन्ति एव। इत्युक्ते एतत्तु वीडियो यदा निर्माणं करोमि ततः बहुदिनात् पूर्वमेव एतस्य निर्माणमादिकं सञ्जातं। तस्मिन् समये कश्चन पृष्टवान् एव अनुवादशिक्षणं मुख्यतः कति प्रकाराः। तत्र सः वदति मातृभाषाविधिः अस्ति, पुस्तकविधिः अस्ति, दुभाषीयविधिः अस्ति, तुलनाविधिः अस्ति। पुनश्च एवमपि तत्र उल्लिखितवती अक्षरानुवादः, छायानुवादः, शब्दानुवादः, तथ्यानुवादः। किन्तु प्रश्नस्य उत्तरे अहमेवम् उक्तवान् अनुवादविधिः त्रिविधं, किन्तु सः प्रमाणेन सः स्थापयति अनुवादविधिः चतुर्विधम् इति। अतः एतस्मिन् विषये मुख्यरूपेण चर्चां कुर्मः, अनुवादविधिः कति विधा इति। अतः सम्प्रति जानीमः प्रारम्भिकसमये अनुवादः इत्युक्ते किम्। यदि वयं समाजे पश्यामः सर्वत्र अनुवादः चलति, केवलं शिक्षाक्षेत्रे अनुवादः प्रचलति इति न। भवन्तः अपि पश्यन्ति इदानीं चलच्चित्राणाम् अपि अनुवादः भवति। दक्षिणभारतीयचलच्चित्राणां साम्प्रतिकसमये बहु डिमाण्ड् अस्ति। अतः तेषां चलच्चित्राणाम् अनुवादः भिन्नभिन्नभाषासु भवति। कन्नडचलच्चित्राणाम् अनुवादः हिन्दीभाषया भवति, पुनश्च तेलुगुचलच्चित्राणाम् अपि हिन्दीभाषया भवति। इदानीं तु आङ्ग्लचलच्चित्राणाम् अपि हिन्दीभाषा अनुवादमादिकं प्रचलति एव। अतः अनुवादस्य महत्त्वं समग्रविश्वे साम्प्रतिकसमये अस्ति एव। अतः अनुवादं यदा छात्रान् वयं पाठयामः तस्मिन् समये अस्माकं किं लक्ष्यं भवेत् एतत् अपि ज्ञातव्यमेव। प्रारम्भिकसमये अस्ति अनुवादः। अनुवाद इति शब्दं यदि वयं पश्यामः अनु उपसर्गपूर्वकं वद धातोः घञ् प्रत्ययस्य योगेन अनुवादः इति शब्दः निष्पन्नः भवति एव। अनुवाद इत्युक्ते पश्चात् कथनम्। इत्युक्ते अनुवाद इति शब्दस्य अर्थं किं भवति अथवा व्युत्पत्तिः किं भवति। अनुवाद इत्युक्ते पश्चात् कथनं। कश्चन किमपि उक्तवान् तस्य नाम तस्य कथनात् पूर्वं तमेव वाक्यं पुनश्च वक्तव्यमेव अनुवादं भवति। इत्युक्ते कश्चन संस्कृतेन किमपि वाक्यम् अवदत्, तस्य कथनात् परं यदि भवन्तः पुनश्च तमेव वाक्यं यदि अनुकरणं कृत्वा वदति तदपि अनुवादः इति उच्यते। यदि तत्र भावस्य किञ्चित् परिवर्तनं भवति अथवा शब्दानां परिवर्तनं भवति, सः क्लिष्टशब्दानां प्रयोगं करोति, भवान् सरलशब्दानां प्रयोगं कृत्वा अत्र छात्रान् बोधयति अथवा वदति, तदपि अनुवादम् इति वक्तुं शक्नुमः। नाम कठिनसंस्कृतः सरलसंस्कृतं प्रति परिवर्तनमेव। तद्वदेव किम् उच्यते, अनुवादः इत्युक्ते पश्चात् कथनम्, अनन्तरं कथनं। केषामपि अन्यभाषागतविचाराणां भाषान्तरेण प्रस्तुति अनुवादः इति उच्यते। अन्यभाषाणां केषाम् अपि अन्यभाषाणां विचाराणाम्, इत्युक्ते अन्यभाषाद्वारा किमपि नाम लिखितमस्ति। इदानीं चिन्तयन्तु, इदानीं बहूनां चलच्चित्राणां किम् अस्ति तत् दक्षिणभारतीयचलच्चित्राणाम् अनुवादं भवति। इदानीं चलच्चित्राणम् आगच्छति, तेषाम् एककालीन 3-4 भाषासु अनुवादं भूत्वा आगच्छति। यथा KGF 2 अस्ति, तत्र अनुवादम् अभवत् एव। नाम मुख्यभाषा तत्र आसीत् तेलुगु अनन्तरं तत्र हिन्दीभाषा तस्य ट्रान्स्लेशन् भूत्वा आगच्छति। कथनस्य अभिप्रायः अस्ति, केषामपि अन्यभाषागतविचाराणाम्, अन्यभाषामध्ये किमपि विचारः अस्ति तस्य भाषान्तरेण प्रस्तुति, अन्यभाषाद्वारा तस्य प्रस्तुतीकरणं, तदेव अनुवादः इति उच्यते। उदाहरणं रूपेण यथा पश्यन्तु, रामायणस्य रचनाकारः अस्ति वाल्मीकिः इति। इदानीं वाल्मीकिरामायणं रचयति, परवर्तिसमये ओडिशाप्रदेशे उत्कलीयः आदिकविः शारलादासः 15शताब्द्यामेव तस्य भाषान्तरणं करोति। संस्कृते अस्ति, सः संस्कृतविद्वान् आसीत्, ओडियाभाषायामपि दक्षता आसीत्, अतः तस्य भाषान्तरणं करोति शारलारामायणम् अथवा शारलामहाभारतः। एवं प्रकारेण तस्य अनुवादं भवति एव। तदेव उच्यते अनुवादः इति। अनुवादार्थं भाषान्तीकरणम्।
अनुवाद इति शब्दस्य अर्थं किम् अस्ति? भाषायाः भाषान्तरीकरणं, भाषायाः परिवर्तनं करणीयम्। एकभाषायाम् उक्तस्य लिखितस्य वा किमपि विषयं सार्थकरूपेण अन्यभाषायां परिवर्तनम् अनुवाद इति उच्यते। एतत् सर्वम् अनुवादशब्दस्य अर्थं भवति। अनुवाद इत्युक्ते एकभाषायां किमपि उक्तिः अस्ति अथवा लिखितमस्ति, तस्य सार्थकरूपेण अन्यभाषाद्वारा परिवर्तनम् एव अनुवाद इति उच्यते। अहमिदानीं प्रायः एकपक्षे अभवत् एव, अहमिदानीं केचन तथैव उक्तीनाम् एव रात्रिकाले तस्य अनुवादं कृत्वा प्रेषयामि एव। जनाः तस्य भिन्नम् अर्थं चिन्तयन्ति, किन्तु प्रकृतपक्षे तत् सर्वम् अनुवाद इति भवत्येव। तद्वदेव अनुवादकार्यम् अनादिकालात् प्रचलति। केवलम् इदानीम् अस्ति इति न, इदानीम् आधुनिकक्षेत्रे केवलम् अनुवादः भवति। इदानीमेव दक्षिणभारतीयचलच्चित्राणाम् अनुवादः भवति हिन्दीभाषा अथवा ओडियाभाषा इति न, इतोपि पूर्वम् अनादिकालात् एव एषा परम्परा प्रचलति एव। यदा कदापि एका नूतनभाषा उत्पन्ना भवति तदा नाम तया भाषया एव अन्यग्रन्थानाम् अनुवादः भवति एव। अतः वक्तुं शक्नुमः अनुवादकार्यम् इदानीन्तन इति न, प्राचीनकालात् प्रचलति एव। उदाहरणमेकं पश्यन्तु, एतत् कश्चन अनुवादितग्रन्थः अस्ति एव। बौद्धदर्शनस्य एकं चित्रमस्ति। बौद्धदर्शनमेव चीनभाषया एव अनुवादम् अभवत् एव। एतदस्ति वज्रछेदिकप्रज्ञापरमितासूत्रं नाम्ना एकं बौद्धग्रन्थः आसीत् एव। यस्य रचनाकारः कुमारजीव आसीत् एव। स संस्कृतात् चीनभाषायाम् अनुवादं कृतवान् एव। कुमारजीव किं कृतवान् एव, एतत् बौद्धग्रन्थं संस्कृतेन आसीत्, तस्य अनुवादं चीनभाषया अनुवादं कृतमेव। विश्वस्य सर्वप्राचीनतम मुद्रितं पुस्तकम् अस्ति एतदपि। एतत् कदा मुद्रितम् अभवत् इत्युक्ते अनुवादं कदा अभवत्? 868 ख्रीष्टाब्दे एव एतदेव तत्र नाम संस्कृतात् चीनभाषां प्रति अनुवादम् अभवत् एव। प्रथमवारं यदि पश्यामः चेत् मोनियर् विल्सन् महोदयः एव आङ्ग्लभाषा अनुवादम् एव पर्यायरूपेण आरम्भं कृतवान्। अनुवादसम्पर्के एव अस्माकं संस्कृतक्षेत्रे, संस्कृतसाहित्यक्षेत्रे बहूनां मतमस्ति, परिभाषाः सन्ति, तदपि स्मरणे स्थापयन्तु। प्राप्तस्य पुनः कथनम् एव अनुवादः। जैमिनीयमाला मध्ये अस्ति, जैमिनीदर्शने एव अस्ति। प्राप्तस्य पुनः कथनं, यत्किमपि भवान् प्राप्तवान् तदेव पुनः वदति चेत् तदपि अनुवादः इति अस्ति। भवान् स्वस्य भावं तत्र प्रकटनं करोति। यथा संस्कृतेन अहं किमपि श्रावितवान् इदानीम्, अथवा यत्किमपि अहम् अत्र वदामि तद् भवन्तः शृण्वन्ति, तदेव अन्येषां पुरतः यदि वदन्ति तदपि अनुवादः इति उच्यते। प्राप्तस्य पुनः कथनम् एव अनुवादः। यद् भवन्तः प्राप्तं कुर्वन्ति तद् पुनः यदि कुत्रचित् वदन्ति तदेव अनुवादः इति अस्ति। कुत्र लिखितमस्ति? तद् जैमिनीमाला मध्ये। प्राप्तस्य पुनः कथनम् एव अनुवादः, प्राप्तस्य पुनः कथने अनुवादः। एतदपि शब्दार्थचिन्तामणिमध्ये उल्लिखितः अस्ति। आवृत्ति अनुवादौ वा एवमस्ति, भर्तृहरि अपि एतद् उल्लिखितवान्, आवृत्ति अपि अनुवादः अस्ति। एतानि काञ्चन एव परिभाषा सन्ति, परिभाषावाक्यानि सन्ति एव। परवर्ती अग्रे पश्यामः। अनुवादः तु एतावत्पर्यन्तं वयं ज्ञातवन्तः अनुवादम् इत्युक्ते किं, पुनश्च अनुवादस्य परिभाषा का अस्ति इति। इदानीम् अनुवादशिक्षणस्य उपयोगिता विषये पश्यामः। अनुवादं वयं छात्राणां कृते दद्मः चेत् तेन कः लाभः अस्ति इति। एकं तु अस्ति एव, अनुवादः यदि छात्राणां कृते वयं दद्मः तेन सह अग्रे गत्वा संस्कृते स्थितानां साहित्यानां सह अन्यभाषया रचनां कर्तुम् अर्हति, प्रकाशितं कर्तुम् अर्हति, अथवा अन्यभाषामध्ये ये साहित्याः सन्ति तेषां साहित्यानाम् अपि संस्कृते सह परिवर्तनं कर्तुम् अर्हति। एतत् मुख्यमस्ति एव। तथापि इतोपि किं किम् अस्ति एकवारं तत्र सिंहावलोकनं वयं कुर्मः। अनुवादेन मूलभाषायाः अनुदितभाषायाश्च उभयोर्भाषयोः ज्ञानं भवति। प्रथमं किमस्ति? अनुवादेन मूलभाषायाः अनुदितभाषायाश्च उभयोर्भाषयोः ज्ञानं भवति। इदानीम् इत्युक्ते पश्यन्तु, अहम् इदानीं किं करोमि, प्रसिद्ध हिन्दी चलच्चित्रगीतानामेव सम्प्रति संस्कृतेन अनुवादकार्यं नाम चालयामि। अत्र किं भवति, यद् हिन्दीभाषाविषये मम ज्ञानवर्धनं भवति, द्वितीयं संस्कृतविषये अपि संस्कृतभाषाक्षेत्रे अपि मम ज्ञानवर्धनं भवति। इत्युक्ते प्रत्येकशब्दस्य अर्थं किं भवति, तत्र संस्कृतशब्दं किं भविष्यति, एतस्मिन् विषये अपि मम संस्कृतक्षेत्रे ज्ञानं भवति। हिन्दीभाषया तस्य शब्दस्य अर्थं किम् अस्ति तदपि ज्ञातुम् अहं प्रयत्नं करोमि। अतः वक्तुं शक्नुमः अनुवादेन मूलभाषा पुनश्च अनुदितभाषायाश्च उभयोर्भाषयोः ज्ञानं वर्धनं भवति एव।
व्याकरणसम्बन्धानां परिपृष्टं भवति। यथा पश्यन्तु अन्यभाषामध्ये यथा उल्लिखितं भवति तथा संस्कृतमध्ये यदा वयं परिवर्तनं कुर्मः तदा सामान्यं परिवर्तनं भवति एव। तत्र कुत्रचित् हिन्दीमध्ये द्वितीयविभक्तिप्रयोगं कृत्वा गीतस्य अर्थम् आनयन्ति, किन्तु संस्कृते तथा न भवति एव। अतः व्याकरणसम्बन्धीयज्ञानस्य परिपुष्टं भवति एव, तस्य व्याकरणक्षेत्रे अपि ज्ञानस्य वर्धनं भवति। छात्राणां शब्दकोशे वृद्धिः भवति, एतदपि स्मरणे स्थापनीयं। शब्दकोशस्य अपि वर्धनं भवति, तस्य डिक्षनरि पवर् वर्धनं भवति अनुवादकार्यद्वारा। अनुवादमाध्यमेन संस्कृतशिक्षणं रोचकं, सरलम्, आकर्षकं, श्रुग्राह्यं च भवति, ग्राह्यं च भवति। इत्युक्ते अनुवादद्वारा यदा वयं पाठयामः अथवा यदा अनुवादद्वारा वयं संस्कृतं पाठयामः तस्मिन् समये अस्माकं शिक्षणं किं भवति, रोचकं भवति। पुनश्च छात्राः अपि सरलतया विषयमपि अवगन्तुं शक्नुवन्ति, कक्षा अपि आकर्षणं भवति। अतः वक्तुं शक्नुमः अनुवादमाध्यमेन संस्कृतशिक्षणं किं भवति, रोचकं भवति। पुनश्च पाठनमपि सरलं भवति। अनुवादं ट्रान्स्लेशन् कृत्वा पाठयामः चेत् बहु सरलम् अस्ति, अत्र संशयः नास्ति एव। अनुवादप्रक्रियया छात्रः विभिन्नासु भाषासु विद्यमानं साहित्यं विजानाति। यदा ट्रान्स्लेशन् कृत्वा वयं पाठयामः तस्मिन् समये किं भवति, अथवा अनुवादं पाठयामः तस्मिन् समये अनुवादप्रक्रियाद्वारा छात्रः भिन्नभिन्नभाषामध्ये साहित्ये अस्ति अथवा तेषां संस्कृतिः अस्ति इत्यादि विषये अपि तेषामपि सामान्यरूपेण ज्ञानवर्धनं भवति। यथा साहित्यसंस्कृतिः एव एकस्य भागस्य अंशद्वयं भवति एव। अतः यथा इदानीं वयं हिन्दीचलच्चित्रमध्ये सीमिताः आसन्, यदा परवर्तिसमये दक्षिणभारतीयचलच्चित्राणां नाम अनुदितम् अभवत् एव, अनुवादं भवति, तस्मिन् समये वयं दक्षिणभारतस्य एव साहित्यसंस्कृतिकलाविषये ज्ञातवन्तः। अतः वक्तुं शक्नुमः अनुवादप्रक्रियाद्वारा छात्राः भिन्नभिन्नभाषामध्ये यानि खलु अस्माकं साहित्यानि सन्ति तेषां विषये अपि तेषां ज्ञानवर्धनं भवति एव। अनुवादबालकेषु सर्जनात्मिकाशक्तिं विकासयितुं सहायकः भवति। अनुवादद्वारा छात्रः स्वस्य रचनात्मककौशलस्य विकासं करोति। यथा इदानीं बहवः जनाः ये उदाहरणरूपेण केवलं वदामि, इङ्ग्राजीभाषां जानन्ति पुनश्च हिन्दीभाषां जानन्ति, ते उद्योगम् इदानीं न कुर्वन्ति, ट्रान्स्लेटर् भूत्वा कार्यं कुर्वन्ति, बहु धनम् उपार्जयन्ति। तद् केवलं न, इदानीं ये खलु युवसमाजः अस्ति सः भिन्नभिन्नभाषां पठति। किमर्थं, तत्र यानि यानि कार्याणि भवन्ति, तत्र यानि साहित्यानि सन्ति तेषाम् अनुवादं करोति, स्वमातृभाषया नाम अधिकं धनम् उपार्जयति। कश्चन चीनभाषा पठति, चीनचलच्चित्राणाम् अनुवादं हिन्दीभाषामध्ये करोति, अनेन तस्य एव धनोपार्जनं भवति। अतः बालकेषु सर्जनात्मकशक्तिः यदस्ति, सर्जनात्मकशक्तिः तस्य विकासम् एव अनुवादद्वारा भवति। पुनश्च संस्कृतं भवति ओडियाभाषायाः जननी। अतः अनयोः भाषायोः शब्दावल्यां रूपरचनायां च अनेकसादृश्यम् अस्ति। अत्र बहवः तादृशाः शब्दाः सन्ति, यथा सूर्यः अस्ति, सूर्यः अस्ति, देवी अस्ति, देवी अस्ति, नदी अस्ति, अत्रापि नदी भवति, पर्वतसंस्कृते ओडियामध्ये पर्वतः। अतः 90% शब्दाः ये सन्ति ते शब्दाः संस्कृतयुक्तशब्दाः सन्ति ओडियामध्ये। अतः वक्तुं शक्नुमः संस्कृतं जननी भवति ओडियाभाषायाः। अत्र ओडिशाप्रदेशस्य प्रमुखं पद्यं भवति, वन्दे उत्कलजननी। अत्र पदत्रयमस्ति, एतदपि संस्कृतमस्ति एव। अतः अनयोः भाषायोः शब्दवल्यां रूपरचनायां च अनेकसादृश्यमस्ति। अत्र प्रायः समानरूपाः भवन्त्येव। संस्कृत ओडियायोः समानतायाः आधारेण अनुवादप्रक्रियया संस्कृतशिक्षणं सरलं सुगमं भवति। अतः संस्कृत ओडिया यतोहि सामान्यं भवति, समानं भवति, तेन आधारेण संस्कृतशिक्षणं किं भवति, अत्यन्तं सरलं भवति, पुनश्च सुगमं भवति। अहं यदा विद्यालये पाठयन् आसं प्रारम्भिकसमये अधिकाधिकसंस्कृतस्य प्रयोगं करोमि। अतः तस्मिन् स्थाने अहं किम् उक्तवान्, कोणे छात्रः अस्ति। अनन्तरम् एकम् उदाहरणं स्थापितवान्, छात्राः अवगच्छन्ति कोणे इत्युक्ते तत्र कोणः अस्ति इत्युक्ते संस्कृते अपि कोणे इत्युक्ते एकस्मिन् भागं दर्शयति, तद्वदेव ओडिया मध्ये अपि समानम् अस्ति। अतः उभयोः समानता भवति। अतः तद्भवशब्दानाम् अधिकाधिकं यदि वयम् अनुवादशिक्षणक्षेत्रे कुर्मः तेन छात्राणां बहु संस्कृतज्ञानस्य वर्धनं भवति एव। परवर्ती अग्रे पश्यामः। एतत् उपयोगिताविषये ज्ञातवन्तः, अनुवादशिक्षणस्य उपयोगिता किम् अस्ति। इदानीम् उद्देश्यानां सम्पर्के सामान्यरूपेण पश्यामः एव। संस्कृत अनुवादशिक्षणस्य उद्देश्यं किम् अस्ति। छात्रेषु शुद्धसंस्कृतं लेखितुम् योग्यता उत्पादनम्। अनुवादं वयं यदा पाठयामः तेन सह अस्माकं किं लक्ष्यमस्ति, छात्रः यथा शुद्धसंस्कृतं लेखिष्यन्ति तदर्थमपि अस्माकं प्रयासं चलति।
व्याकरणसम्बन्धीयज्ञानस्य अपि नाम वर्धनं भवति। व्याकरणशिक्षणके व्याकरणं तु वयं पाठितवन्तः। इदानीं लट् लकारं वयं पाठितवन्तः, किन्तु लट् लकारपाठनात् परं तस्य प्रयोगः कथं कुर्मः, इदानीं नूतनानां वाक्यानां सः स्वयं चिन्तयित्वा लिखति, अथ वयं तेषां कृते साम्प्रतिक एकं घटनाम् एव तस्य कृते दद्मः। संवादपत्रतः एकं घटनां दद्मः भारतस्य उपराष्ट्रपतिचयनसमये चयनविषये। इदानीं सः भारतस्य उपराष्ट्रपतिचयनविषयं सः संवादपत्रतः दृष्ट्वा वर्तमानकालं व्यवहारं कृत्वा सः लिखति, तेन तस्य व्याकरणज्ञानस्य वर्धनं भवति। परवर्तिसमये अस्ति संस्कृतभाषायाः माध्यमेन स्वविचारान् प्रकटयितुं योग्यतायाः विकासः। संस्कृतद्वारा स्वविचारान् प्रकटनार्थम् अस्माकं किं लक्ष्यमस्ति, संस्कृतभाषायाः विकासः। तदर्थं वयं किं कुर्मः, सः यत्किमपि चिन्तयति स्वमातृभाषया सः चिन्तयति, तत्सर्वं वयं संस्कृतद्वारा नाम प्रकाशनार्थम् अथवा प्रकटनार्थं वयं प्रयत्नं कुर्मः। एतदपि अस्माकम् एकं लक्ष्यं भवति। संस्कृतभाषायाः माध्यमेन स्वविचारान् प्रकटयितुं योग्यतायाः विकासं वयं कर्तुं शक्नुमः एव। छात्रेषु विविधासु भाषासु विद्यमानसाहित्यस्य तुलनात्मकं ज्ञानप्रदानं। नाम भिन्नभिन्नसाहित्यग्रन्थाः सन्ति, तेषु साहित्यग्रन्थेषु यत्किमपि तुलनात्मकम् अस्ति। इत्युक्ते पश्यन्तु, उदाहरणमेकं वदामि। एकस्य छात्रस्य कृते वयं किं कुर्मः, वाल्मीकिरामायणं दद्मः, नाम पुनश्च तस्य कृते एकं हिन्दीद्वारा विरचितं रामचरितमानसं दद्मः, पुनश्च अन्यमेकं तत्र अन्यम् ओडियारामायणं दद्मः एव, दाण्डीरामायणम् अस्ति। रामायणत्रयं दद्मः, एकं हिन्दीभाषया वदति रामचरितमानसः, संस्कृते अस्ति वाल्मीकिरामायणः, अत्र दाण्डीरामायणः। एवं प्रकारेण रामायणत्रयं ग्रन्थः, रामायणस्य ग्रन्थत्रयं तस्य पुरतः अस्ति। उभयोः मध्ये त्रिषु ग्रन्थेषु विद्यमानसाहित्य दाण्डीरामायणे अलङ्कारः कीदृशः अस्ति, तस्मिन् समये साहित्यस्य कीदृशी साहित्यस्य समृद्धिः कथम् आसीत् इत्यादि विषयस्य तत्र तुलनां कर्तुम् अर्हति। ओडियासाहित्ये पुनश्च संस्कृतसाहित्यमध्ये कः प्रभेदः अस्ति, अथवा हिन्दीसाहित्यमध्ये ओडियासाहित्यमध्ये कः प्रभेदः अस्ति, हिन्दीसाहित्ये संस्कृतसाहित्यमध्ये कीदृशः प्रभेदः अस्ति, अतः सः तुलनां कर्तुम् अर्हति। तेन अपि तस्य भाषाविकासः भवत्येव। भावे संस्कृतसाहित्यस्य समृद्धीकरणं, यथा इदानीम् अहम् एतत् कार्यं करोम्येव। आधुनिकै भावी इत्युक्ते इदानीं भवन्तः पश्यन्तु, संस्कृते सर्वम् अस्ति, इदानीं किं नास्ति इति नास्ति, सर्वम् अस्ति, किन्तु संस्कृते शायरी इति विषयः नास्ति एव। संस्कृते जनानां भिन्नभिन्नवाक्यानि उपदेशानि सन्ति, किन्तु संस्कृते शायरी इति विषयः नास्ति। तदर्थम् इदानीम् अहं किं करोमि, यत्किमपि हिन्दीमध्ये शायरी अस्ति तस्य अनुवादं करोमि केवलं संस्कृतेन। तेनापि आधुनिकभावः संस्कृते साहित्यस्य अपि समृद्धं भवति। छात्रेषु शब्दज्ञानस्य अभिवर्धनं भवति। अनुवादसमये अहं स्वयं बहूनां शब्दानां ज्ञानं प्राप्तवान्। यथा हिन्दीभाषा अस्ति धोखा, धोखा इति शब्दस्य तत्र अनुवादं भवति वञ्चनम् इति, प्रवञ्चनम् इति भवति एव। अतः वक्तुं शक्नुमः, अनेन छात्राणां शब्दज्ञानस्य अपि अभिवर्धनं भवति एव। अस्माकं किं किं दायित्वं, यदा अनुवादं वयं कुर्मः तस्मिन् समये अस्माकं किं किं कर्तव्यं, प्रारम्भिककर्तव्यं भवति मूलग्रन्थस्य भावं यथावत् कर्तुम् अनुवादकस्य प्रथमकर्तव्यं। यद् मूलग्रन्थे अस्ति तद्वत् एव अत्रापि भवेत्, एतद् अस्माकं प्रधानं कर्तव्यं भवेत्। यदि मूलग्रन्थे यथा तथैव वयं न स्थापयामः ते तत्र अर्थस्य अनर्थं भवत्येव। अतः वक्तुं शक्नुमः, मूलग्रन्थस्य भावं यथावत् कर्तुं वयं प्रयत्नं कुर्मः, प्रथमं कर्तव्यं। द्वितीयमस्ति शैली, लेखनशैली मूलरचनायाः अनुरूपा भवेत्। अस्माकं शैली अस्ति अथवा यद् लेखनम् अस्ति तद् मूलरचनायाः अनुरूपं भवेत्। तत्र रामायणः अहं श्रुतवान् कुतः चेत्, कश्चन तमिळ् रामायणं लिखति, तस्मिन् समये यदा रावणः सीतां नयति तस्मिन् समये सीता रावणस्य विरोधं न करोति तत्र लिखितम् अस्ति। इतोपि तत्र किञ्चित् अपशब्दानाम् प्रयोगः अस्ति, अहं तद् न वदामि अत्र। शैली, लेखनशैली तत्र भिन्नम् अस्ति। सः वाल्मीकिरामायणं सम्यक् रूपेण न पठितवान्, यस्मात् कारणात् सः भिन्नं तत्र लिखति। शैली, लेखनशैली मूलरचनया अनुरूपा भवेत्, समाना भवेत् एव। अत्र एकं विषयमस्ति, कश्चन इदानीम् इतिहासं वयं पठामः, इतिहासमध्ये किम् अस्ति, सर्वे भिन्नं भिन्नं मतं स्थापयन्ति, सर्वे अनुवादकाः, सर्वेषां मतं भिन्नं भिन्नं भवति। अनुवाद यथा मूलग्रन्थः तथा सुलभः भवेत्। यथा सुलभरूपेण अथवा सम्यक् रूपेण अनुवाद नाम मूलग्रन्थः अस्ति तद्वत् एव अनुदितः ग्रन्थः अपि भवेत्। तत्रापि अस्माकं ध्यानं भवेत् एव। कर्तव्यत्रयं किं किं,
प्रारम्भिकसमये यथा यद्ग्रन्थे यथा अस्ति तस्य तथैव अनुवादः भवेत्। प्रथमं लिखितविषये अपि समानरूपेण भवेत् एव, पुनश्च अनुवादितग्रन्थः मूलग्रन्थतः सुलभः भवेत् एव। इदानीं केचन सामान्यविषयाः सन्ति, एते कश्चन सामान्यतः वक्तुं न शक्नुमः, मूलविषयाः सन्ति इति वक्तुं शक्नुमः एव। अनुवाद अभ्यासस्य त्रयप्रकाराः सन्ति। यदा वयम् अनुवादं कुर्मः तस्मिन् समये अस्माकं प्रकारत्रयं भवति। संस्कृतस्य मातृभाषायाम् अनुवादः, पुनश्च मातृभाषया संस्कृते अनुवादः, पुनरनुवादः इति। एवं प्रकारेण अनुवादस्य प्रकारत्रयं भवति। संस्कृतस्य मातृभाषायाम् अनुवादः पश्यन्तु। संस्कृते एकं वाक्यम् अहमत्र लिखितवान्, डिम्बः किलालम् अश्नाति इति। डिम्बः किलालम् अश्नाति, एतस्य वाक्यस्य मातृभाषा, मम मातृभाषा इदानीं चिन्तयन्तु हिन्दी, यतोहि सम्पूर्ण सीरीज़ अहं संस्कृतेन करोमि, कदाचित् उत्कलात् बहिस्थछात्रः अपि एतस्य नाम ज्ञानं प्राप्नोतु एवं विचिन्त्य हिन्दीभाषायां स्थापितवान् एव। डिम्बः किलालम् अश्नाति, एतस्य वाक्यस्य अर्थं किमस्ति? यदि सामान्यरूपेण वयं पश्यामः, शिशु जल पी रहा है, बच्चा जल पी रहा है, तस्य अर्थं भवति एवम्। इदानीं मातृभाषातः संस्कृते अनुवादं पश्यन्तु। मातृभाषायां वाक्यमस्ति शिशु जल पी रहा है, तस्य संस्कृते अनुवादं कुर्मः चेत् किं भवति? शिशु जलं पिबति। इत्युक्ते तत्र साहित्यिकस्य एव ज्ञानं प्रयोगं भवति एव। कः कीदृशस्य शब्दस्य प्रयोगं करोति? डिम्बः किलालम् अश्नाति इत्युक्ते तत्र अर्थं भवति शिशु जल पी रहा है। शिशु जल पी रहा है, एतस्य अर्थं भवितुमर्हति संस्कृते डिम्बः किलालम् अश्नाति अथवा शिशु जलं पिबति। सरलसंस्कृतम् अत्र स्थापितवान् केवलं। पुनरनुवाद, मातृभाषा अनुवादः भवति, संस्कृतात् मातृभाषां प्रति गच्छति, मातृभाषा संस्कृतं प्रति गच्छति, तर्हि पुनरनुवादः किमस्ति? पुनरनुवादः भवति, अत्र पश्यन्तु, डिम्बः किलालम् अश्नाति, एतत् नाम किं क्लिष्टं संस्कृतम् अभवत् एव। द्वितीयं वाक्यमस्ति शिशु जल पी रहा है, एतत् हिन्दीद्वारा रचितम् अस्ति एव। शिशु जल पी रहा है, तस्य हिन्दी भवति। इदानीं पुनः तस्य वाक्यस्य अनुवादं भवति, डिम्बः किलालम् अश्नाति, एतस्य अनुवादं किं भवति? शिशुः जलं पिबति। एतत् कष्टसंस्कृतात् मातृभाषां प्रति अनुवादः, मातृभाषातः सरलसंस्कृतं प्रति अनुवादः। एषा प्रक्रिया कदा प्रारब्धा? यदा आङ्ग्लजनाः भारते आसन्, इङ्ग्रेजजनाः, तस्मिन् समये ते एतस्य प्रारम्भं कृतवन्तः एव। तेषां संस्कृतपठने रुचिः आसीत्, अतः ते किं कृतवन्तः? प्रारम्भिकसमये संस्कृते विद्यमानं ज्ञानं आङ्ग्लभाषाद्वारा अनुदितं, पुनश्च आङ्ग्लभाषातः नाम पुनश्च संस्कृते अनुवादम्, एवं तेषां कार्यम् आसीत्। किन्तु अन्तिमसमये ते एतत् संस्कृतं, सरलसंस्कृतं त्यक्तवन्तः, केवलं संस्कृतात् आङ्ग्लं प्रति गतवन्तः एव। अतः संस्कृतात् मातृभाषां प्रति अनुवादः, पुनश्च मातृभाषातः संस्कृते अनुवादः, पुनरनुवादः, एतेषु विषयेषु ज्ञातवन्तः इति चिन्तयामि। अग्रे पश्यामः एव। अनुवादस्य भेदाः। अनुवादस्य केचन भेदाः सन्ति। अक्षरषु अनुवादः, छायानुवादः अथवा भावानुवादः, तथ्यानुवादः, एवं प्रकारेण त्रिषु भागेषु विभक्तः भवति। अक्षरशः अनुवादः इत्युक्ते अक्षरेण सह चलति एव, यत् अक्षरमस्ति तदेव वक्तव्यं। यथा कार् मध्ये स्थानं नास्ति इति संस्कृतवाक्यमस्ति। कार् मध्ये इत्युक्ते अत्र हिन्दी मध्ये किं भवति? कार् मे। स्थानम् इत्युक्ते एकं तत्र शब्दं भवति, जगः इति भवति। केषुचित् स्थानेषु हिन्दीभाषायां कमरा इति भवति एव। तत्र घर में जगह नहीं है इत्युक्ते घर में जगह, कमरा नहीं है इत्युक्ते स्थानं नास्ति। अतः अक्षरेण सह यदा वयम् अनुवादं कुर्मः तस्मिन् समये किं भवति? स्थानमिति शब्दस्य कदाचित् कमरा इति अपि आगच्छति एव, प्रकोष्ठ इति आगच्छति। तथैव अन्यम् एकम् उदाहरणं पश्यन्तु। यदि वयं अक्षरस्य अनुवादं यदि कुर्मः पद्यक्षेत्रे, एकं पद्यं प्रहेलिकां श्रावयामि। युधिष्ठिरस्य या कन्या नकुलेन विवाहिता, पूजिता सह देवेन, सा कन्या वरदास्तु मे। एषा प्रहेलिका अस्ति। प्रहेलिकायाः अनुदितं करोति इदानीम् अक्षरेण सह अनुवादं, तत्र अर्थं भिन्नं भवति। युधिष्ठिरस्य या कन्या इत्युक्ते युधिष्ठिर इत्युक्ते अत्र युधिष्ठिरम् अवगच्छति कश्चन, या कन्या तस्य या कन्या अस्ति। नकुलेन इत्युक्ते नकुलं बोधयति। अतः अक्षरेण सह अनुवादः सर्वत्र योग्यः न भवति। अक्षरस्य अनुवादः सर्वत्र अपि योग्यः न भवति। अधिकाधिकपद्य अनुवादे तु कदापि न। केषुचित् स्थानेषु एतस्य उपयोगः भवति। अतः अक्षरस्य अनुवादः इत्युक्ते प्रत्येक अक्षरं यथा अस्ति तद्वत् एव अनुवादं। परवर्ती समये अस्ति
छायानुवादः अथवा भावानुवादः। केचन जनाः एतस्य भागद्वयं कुर्वन्ति। छायानुवादः अथवा भावानुवादः इत्युक्ते किं भवति? छायानुवादं पश्यन्तु, तत्र यथा अस्ति उल्लिखित तद्वत् एव तस्य अनुवादं करणीयं, तस्य भावं ज्ञातव्यं। यथा अस्ति पश्यन्तु, एकम् उदाहरणं भवतां पुरस्तात् एव अस्ति। कार् मध्ये स्थानं नास्ति, संस्कृते अस्ति। तस्य यदा वयं हिन्दीभाषया अनुवादं कुर्मः, कार् में स्थान नहीं है, तत्र भावम् आगच्छति एव। तद्वद् एकम् अन्यम् उदाहरणमस्ति। प्रहेलिका यत् आसीत् तदेव पश्यन्तु, या प्रहेलिका आसीत्, युधिष्ठिरस्य या कन्या नकुलेन विवाहिता पूजिता सहदेवेन सा कन्या वरदास्तु मे। अत्र भावं दृष्ट्वा एव भवान् अनुवादं करोतु। युद्धे या स्थिरं भवति स भवति नाम हिमालयः, हिमालयस्य या कन्या भवति सा भवति पार्वती। एवं प्रकारेण तस्य भावं यदा आनयामः तस्मिन् समये तत्र अर्थमपि भिन्नं भवति एव। अतः भावानुवादः इत्युक्ते सम्पूर्णं विषयं सः पश्यति, विषयं पठित्वा सः अनन्तरं तस्य अनुवादं करोति, तदेव भवति भावानुवादः इति। तस्मिन् क्षेत्रे भावं किम् अस्ति तदेव केवलं द्रष्टव्यमेव। प्रत्येकम् अक्षरं दृष्ट्वा न लेखनीयं। यथा भवन्तः रामायणस्य किमपि अनुच्छेदं पठितवन्तः अथवा किमपि कथायाः भागं पठितवन्तः अथवा मेघदूतस्य एकं भागं भवन्तः पठितवन्तः, तत्र किं भागे किं भवति तदेव स्वयं भवन्तः तदा यदा अनुवादं कृत्वा लिखन्ति तदेव उच्यते भावानुवादः इति। परवर्ती समये तथ्यानुवादः। यद् भवन्तः किमपि तथ्यं प्राप्तवन्तः, संवादपत्रमध्ये भवन्तः दृष्टवन्तः, साम्प्रतिकसमये भारतस्य उपराष्ट्रपतिरूपेण कश्चन नियुक्तिः प्राप्तवान् इति, अथवा तस्य नियुक्तिः सञ्जाता, सः शपथपाठं नीतवान् इति। समानरूपेण तमेव तथ्यं भवन्तः यद् अनुवादं कुर्वन्ति तदेव उच्यते तथ्यानुवादः इति। तत्र यद्भावम् अस्ति समानरूपेण तस्य भावं तथ्यमेव भवन्तः अनुवादं कुर्वन्ति, अतः तत्र अक्षरेण सह अनुवादस्य आवश्यकता नास्ति। यः लेखकः यथा लिखितवान् तस्य लेखनानुगुणमपि भवन्तः अनुवादं न कुर्वन्ति, भवन्तः स्वयं तथ्यं प्राप्तवन्तः, अतः तत्र भावना नास्ति, अक्षरेण सह अनुवादः नास्ति, अतः तद्भवति तथ्यानुवादः इति। अग्रे पश्यन्तु, परवर्ती समये अस्ति एतत्तु भवति अनुवादस्य भेदाः: अक्षरानुवादः, छायानुवादः, तथ्यानुवादः। अनुवादशिक्षणाय विधयः। एतावत्पर्यन्तं भवन्तः क्लियर् अभवन् इति चिन्तयामि। तथापि एकवारं दर्शयामि, भवन्तः अवगच्छन्तु एव। एतावत्पर्यन्तम् अनुवादस्य भिन्नभिन्नविभागानां विषये वयं दृष्टवन्तः। प्रारम्भिकसमये अनुवाद अभ्यासस्य त्रयप्रकारः। यदा वयम् अनुवादम् अभ्यासं कारयामः तस्मिन् समये एतेषां प्रयोगं कुर्मः। इत्युक्ते प्रारम्भिकसमये वयं संस्कृतात् मातृभाषया अनुवादं कर्तुं शक्नुमः, परवर्तिसमये मातृभाषातः संस्कृतेन अनुवादं, तदनन्तरं पुनरनुवादः। एषा प्रक्रिया भवन्तः द्रष्टुम् अर्हन्ति। अष्टमकक्षायां यद् संस्कृतपुस्तकम् अस्ति, अस्माकं भाषासौरभम् इति संस्कृतपुस्तकं भवति, तत्र भवन्तः संस्कृतात् मातृभाषां प्रति अनुवादं भवति। नवमी दशमी कक्षा मध्ये मातृभाषातः संस्कृते अनुवादं भवति। अनेन छात्राणां संस्कृतस्य अभ्यासं भवति एव। परवर्ती समये एतदासीत् एव अनुवादः यदा वयं कुर्मः तदेव यदा संस्कृतात् ओडियाम् आनयामः अथवा ओडियातः संस्कृतं नयामः तस्मिन् समये किं करणीयं? कुत्रचित् केषुचित् स्थानेषु वयम् अक्षरेण सह अनुवादं कर्तुं शक्नुमः, केषुचित् स्थानेषु वयं छायानुवादं कर्तुं शक्नुमः, केषुचित् स्थानेषु वयं तथ्यानुगुणमपि अनुवादं कर्तुं शक्नुमः। एतदपि ज्ञातव्यमेव। परवर्ती समये अस्ति अनुवादशिक्षणस्य विधीनां विषये जानीमः एव। त्रयविधयः सन्ति। एकं भवति पुस्तकविधिः, अन्यमेकम् अस्ति द्विभाषात्मकविधिः, तुलना एवं अनुकरणविधिः इति। पुस्तकविधिः पश्यन्तु। यदा वयम् अनुवादछात्राणां कृते पाठयामः तस्मिन् समये वयं पुस्तकस्य सहायतां नयामः। अतः रचनाकौमुदी इति अपि एकं पुस्तकमपि नाम सर्वत्र प्रयुज्यते एव। पुस्तकानां सहायतां नयामः। कुतः आनीवः? वाक्यानि साक्षात् तु छात्राणां कृते वयं न दातुं शक्नुमः, अतः पुस्तकानां सहायतां वयं नेतुं शक्नुमः एव। अतः अनुवादपुस्तकं यदा भवन्तः पश्यन्ति तस्मिन् समये अनुवादपुस्तके प्रारम्भिकसमये किं भवति? केचन संस्कृतशब्दानां लघुवाक्यं रामः खादति, वर्तमानकाले अस्ति, रामः खादति, रामः चलति, एवं प्रकारेण लघु लघु वाक्यानि भवन्ति। परवर्ती समये किञ्चित् कष्टवाक्यानां प्रयोगः भवति। अतः वक्तुं शक्नुमः पुस्तकविधिः इत्युक्ते अत्र अधिकाधिकः पुस्तकस्य सहायतां नयति, पुस्तके अपि तथैव सरलात् कठिनं प्रति नयति, तदेव तत्र भवति एव पुस्तकविधिमध्ये। पुस्तकस्य सहायताद्वारा यद् अनुवादशिक्षणं भवति तदेव उच्यते पुस्तकविधिः। परवर्ती समये अस्ति द्विभाषात्मकविधिः। द्विभाषा इत्युक्ते भाषाद्वयोः नाम तत्र कार्यं चलति। एतद् भवन्तः कुत्र द्रष्टुं पारयन्ति? यथा
विदेशेषु कश्चन ट्रान्स्लेटर् भवति। यथा यदा भारतस्य प्रधानमन्त्री विदेशं प्रति गच्छन्ति, तत्र कश्चन अनुवादकः तेन साकं गच्छति। सः यद् वदति तस्य अनुवादं कृत्वा जनान् श्रावयति। अथवा उभयोः मध्ये यदा वार्तालापः भवति, तस्मिन् समये यथा चिन्तयन्तु चीनदेशं प्रति भारतस्य प्रधानमन्त्री गतवान्। तत्र नाम चिन्तयन्तु केनचित् सह स्ववार्तां कर्तुम् इच्छति, सः हिन्दीम् अथवा आङ्ग्लं न जानाति, प्रधानमन्त्री मोदी महोदयः चीनभाषां न जानाति। अतः उभयोः मध्ये किं कार्यं भवति, ट्रान्स्लेटर् इत्यस्य कार्यं प्रचलति एव। सः द्विभाषां वदति। केषुचित् गोष्ठीमध्ये अपि सा परम्परा प्रचलति, औपचारिकसम्मेलने अपि तथा भवति। तस्मिन् स्थाने भाषाद्वयं प्रचलति। एकः अन्यभाषाद्वारा वदति, तस्य अनुवादम् एव सः कृत्वा पुनश्च वदति एव। यथा एकस्मिन् स्थाने अहं दृष्टवान्, तमिल्प्रदेशे, तमिल्नाडुप्रदेशे राहुल् गान्धी महोदय तत्र हिन्दीभाषया वदति, कश्चन अनुवादकः तत्र तस्य तमिल्भाषा अनुवादं कृत्वा वदति एव। एतदेव भवति द्विभाषात्मकविधिः इति। परवर्तिसमये अस्ति तुलना पुनश्च अनुकरणविधिः इति। केचन तुलनम् अनुकरणं भिन्नं भिन्नं कृत्वा वदन्ति। तुलना इत्युक्ते तत्र तुलनां करणीयम्, अनुकरणम् इत्युक्ते शिक्षकस्य अनुकरणं करणीयं भवति। अस्मिन् विधौ शिक्षकः प्रथमम् अनुवादं प्रस्तौति, छात्रः तं सम्पूर्णरूपेण अवगच्छति। इदानीं शिक्षकः एकं वाक्यं वदति, तस्य अर्थं छात्रः सम्पूर्णरूपेण अवगच्छन्ति। तत्पश्चात् शिक्षकाः मातृभाषया अथवा अन्यभाषया च वाक्यम् अनुच्छेदं वा यत्किमपि अनुवादसदृशं भवति तत् छात्राणां समक्षं प्रस्तुवन्ति। छात्रः आदर्श अनुवादस्य अनुकरण आधारेण अनुवादं कुर्वन्ति। अतः अयं विधिः अनुकरणविधिः उच्यते। उदाहरणम् एकं स्थापयामि, पश्यन्तु। शिक्षकः वदति रामः पठति, अनन्तरं क्षम्यतां रामः पठति। अत्र अर्थं किं भवति, सः तत्र वदति रामः पठति, राम पढ़ रहा है अथवा राम पढुछि। तद्वदेव अनन्तरं सः शिक्षकः वाक्यान् ददाति, रामः गच्छति। इदानीं छात्राः वदन्ति गच्छति इत्युक्ते गमनं क्रियां भवति, अतः राम जा रहा है अथवा राम जाउछि। तद्वदेव रामः भिन्नं भिन्नं वाक्यानि भवितुम् अर्हति। रामः पिबति, तदा छात्राः वदन्ति राम पी रहा है। एतत् सर्वं किं भवति, अनुवादम् एव भवति एव। अनुकरणं प्रारम्भिकसमये शिक्षकः सम्यक् रूपेण बोधयति, अतः छात्राः तस्य अर्थम् अवगच्छन्ति। अनन्तरं स्वयं ते लघु लघु वाक्यानाम् अनुवादं प्रारम्भं कुर्वन्ति। अतः तदेव उच्यते अनुकरणविधिः अथवा तुलनाविधिः इति। अतः एतत् सर्वमासीत् अनुवादशिक्षणस्य पद्धतिः इति। इदानीं प्रश्नद्वयम् अस्ति, वयं तयोः प्रश्नयोः समाधानमपि कुर्मः। अनुवादशिक्षणस्य उच्चस्तरस्य कृते सर्वाधिक उपयुक्ता विधिः अस्ति दण्डप्रदानं, सद्रव्यव्यवहारशिक्षणं, पुस्तकपुरस्कारदानं, स्वेच्छाचरणम्। अनुवादशिक्षणसमये उच्चतरस्य कृते सर्वाधिक उपयुक्ता विधिः एतेषु किं भवति, अनुवादं भवन्तः पाठयन्ति, तस्मिन् समये उच्चस्तरीयछात्राणां कृते किं सर्वाधिक उपयुक्ता विधिः अस्ति पश्यामः चेत् अत्र समीचीनविकल्पः भवति एव। अन्तिमं विकल्पः एव स्वेच्छाचरणं। छात्राणां स्वच्छतां प्रदानं कुर्मः। भवन्तः यथा कथञ्चित् अपि एकं लघुवाक्य, एकम् अनुच्छेदम् अथवा किमपि स्वयं विरचनां कृत्वा एव स्थापयन्तु इति। अतः स्वेच्छाचरणं तेषां कृते निश्चयेन दातव्यमेव। अनुवादशिक्षणस्य किं प्रारम्भिकम् अस्माकं लक्ष्यं भवेत्, नाम उच्चस्तरीयछात्राणां कृते छात्रेषु स्वेच्छाचरणं दातव्यमेव। अन्यत् ते अधिकाधिक अनुवादं कर्तुं शक्नुवन्ति एव। माध्यमिक अथवा प्राथमिकस्तरे भिन्नं भवेत् एव। सामान्यतः अनुवादस्य कति भेदाः सन्ति, सामान्यतः अनुवादस्य त्रयः भेदाः सन्ति एव। सम्यक् विकल्पः भवति एव, अनुवादस्य त्रयः भेदाः सन्ति। मित्राणि, एतदेव अद्यतनसत्रमासीत्, यत्र वयम् अनुवादशिक्षणसम्पर्के चर्चां कृतवन्तः। यदि एतत् सम्बन्धीय किमपि संशयः अथवा समस्या अस्ति, कामेण्ट् बाक्स् मध्ये निश्चयेन पृच्छन्तु। अग्रे मिलामः, तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरम्।